अथ कुशोत्पतनी अमावस्या, कुशग्रहणी अमावस्या, पिठोरा अमावस्या, पित्र स्तुति पाठ। ओम अर्चितानाम मूर्तानाम पितृणाम दीप्त तेजसाम नमस्यामि सदा तेसाम ध्यानिनाम दिव्य चक्षुषाम इंद्रादीनाम च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणाम तथान्येषाम तान् नमस्यामि कामदान् मन्वादीनाम मुनीन्द्राणाम सूर्याचंद्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पित्रे नप्सुदधावपि नक्षत्राणां ग्रहाणां च वायव्य अग्नयोर्भस्तथा द्यावा पृथिवी वोश्च तथा नमस्यामि कृतांजलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रिन् नमस्येऽहं कृतांजलिः प्रजापतेः कश्यपाय शोभाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृतांजलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमा धारान् पितृगणान् योगमूर्ते धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पृतन्नहं अग्निमोसमहं विश्वं यद् एतदशेषतः ये तु तेजसी ये चैते सोमसूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मा स्वरूपिणः तेभ्यो खिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुवः। ॐ अर्चितानां मूर्तानां पितृणां दीप्त तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्य चक्षुषां इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचंद्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पित्रे नप्सुदधावपि नक्षत्राणां ग्रहाणां च वायव्य अग्नयोर्भस्तथा द्यावा पृथिवी वोश्च तथा नमस्यामि कृतांजलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रिन् नमस्येऽहं कृतांजलिः प्रजापतेः कश्यपाय शोभाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृतांजलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमा धारान् पितृगणान् योगमूर्ते धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पृतन्नहम् अग्निमोसमहं विश्वं यद् एतदशेषतः ये तु तेजसी ये चैते
सोम सूर्य अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मा स्वरूपिणः तेभ्यो खिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुवः। अर्चितानां मूर्तानां पितृणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पित्रे नप्सुदधावपि नक्षत्राणां ग्रहाणां च वायव्य अग्नयोर्भस्तथा द्यावा पृथिवी वोश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्त तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमा धारान् पितृगणान् योगमूर्ते धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पृतन्नहम् अग्निमोसमहं विश्वं यद् एतदशेषतः ये तु तेजसी ये च ते सोमसूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मा स्वरूपिणः तेभ्यो खिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुवः। ॐ अर्चितानां मूर्तानां पितृणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पित्रे नप्सुदधावपि नक्षत्राणां ग्रहाणां च वायव्य अग्नयोर्भस्तथा द्यावा पृथिवी वोश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमा धारान् पितृगणान् योगमूर्ते धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्
अग्निरूपांस्तथैवान्यान् नमस्यामि प्रतन्नहम् अग्नि मोसमहम् विश्वम् यद् एतदशेषतः ये तु तेजसी ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मा स्वरूपिणः तेभ्यो खिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुवः। अर्चितानां मूर्तानां पितृणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पित्रे नप्सुदधावपि नक्षत्राणां ग्रहाणां च वायव्य अग्नयोर्भस्तथा द्यावा पृथिवी वोश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यश्च तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमा धारान् पितृगणान् योगमूर्ते धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि प्रतन्नहम् अग्नि मोसमहं विश्वं यद् एतदशेषतः ये तु तेजसी ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मा स्वरूपिणः तेभ्यो खिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुवः। अर्चितानां मूर्तानां पितृणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पित्रे नप्सुदधावपि नक्षत्राणां ग्रहाणां च वायव्य अग्नयोर्भस्तथा द्यावा पृथिवी वोश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यश्च तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे।
सोमा धारान पितृगणान योगमूर्ते धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पृतन्नहं अग्निमोसमहं विश्वं यद् एतदशेषतः ये तु तेजसी ये च ते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मा स्वरूपिणः तेभ्यो खिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुवः। अर्चितानां मूर्तानां पितृणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितृनप्सूदधावपि नक्षत्राणां ग्रहाणां च वायव्य अग्नयोर्भस्तथा द्यावा पृथिवी वोश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस् तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमा धारान् पितृगणान् योगमूर्ते धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पृतन्नहम् अग्निमोसमहं विश्वं यद् एतदशेषतः ये तु तेजसी ये च ते सोमसूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मा स्वरूपिणः तेभ्यो खिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुवः। अर्चितानां मूर्तानां पितृणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितृनप्सूदधावपि नक्षत्राणां ग्रहाणां च वायव्य अग्नयोर्भस्तथा द्यावा पृथिवी वोश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा
नमस्यामि कृतांजलिः। नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमा धारान् पितृगणान् योगमूर्ते धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पृतन्नहम् अग्निमोसमहं विश्वं यद् एतदशेषतः। ये तु तेजसी ये च ते सोमसूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मा स्वरूपिणः। तेभ्यो खिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुवः। अर्चितानां मूर्तानां पितृणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान्। पित्रे नप्सूदधावपि नक्षत्राणां ग्रहाणां च वायव्य अग्नयोर्भस्तथा द्यावा पृथिवी वोश्च तथा नमस्यामि कृतांजलिः। देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रिन् नमस्येऽहं कृतांजलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृतांजलिः। नमो गणेभ्य सप्तभ्यस्त तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमा धारान् पितृगणान् योगमूर्ते धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पृतन्नहम् अग्निमोसमहं विश्वं यद् एतदशेषतः। ये तु तेजसी ये च ते सोमसूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मा स्वरूपिणः। तेभ्यो खिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुवः। ॐ अर्चितानां मूर्तानां पितृणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान्। पित्रे नप्सूदधावपि नक्षत्राणां ग्रहाणां च वायव्य अग्नयोर्भस्तथा द्यावा पृथिवी वोश्च तथा नमस्यामि कृतांजलिः। देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान्
अक्षयस्य सदा दात्रिन् नमस्येहं कृतांजलिः। प्रजापतिः कश्यपाय शोभाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृतांजलिः। नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमा धारान् पितृगणान् योगमूर्ते धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पृतन्नहम् अग्निमोसमहं विश्वं यद् एतदशेषतः। ये तु तेजसी ये चैते सोमसूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्यो खिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुवः।